नाम्नां संगतिः कथं भवति तदत्र अद्य अध्येयम्। ओम नारायणः परो व्यक्तादण्डमव्यक्तसम्भवः अन्नस्य अन्तस्तु मे लोका सप्तदीपा च मेदिनी। चतुर्थोऽध्यायः। चतुर्थोऽध्यायः। व्यूहान्तर वासुदेवादयो देवाः प्रत्येकं तु त्रिधा त्रिधा। व्यूह वासुदेवादीनां व्यूह इति संज्ञा भवति और वासुदेवादीनाम् एकैकस्य एकैकस्य यत् भवति व्यूहान्तर इति संज्ञा भवति। व्यूहान्तरः व्यूहान्तराणां ये भवतां दक्षिणे आचमन मंत्राणां केशव नारायण इति केशवः नारायणः माधवः इति भवन्ति वासुदेवस्य। अग्रे केशव नारायण संकर्षण गोविंद विष्णु मधुसूदन। संकर्षण गोविंद विष्णुः भविष्यति संकर्षणस्य प्रद्युम्नस्य गोविंद विष्णु मधुसूदन एवमेव क्रमः वर्तते। गोविंद विष्णु मधुसूदन अर्थात् 12 नाम्नां भवन्ति एकैकस्य वासुदेवस्य त्रिः इति क्रमेण 12 व्यूहान्तरा भवन्ति। व्यूहान्तरा तदनन्तरम् आसीत् 24 अवताराणां। तत्र 24 अवतारेषु केषां 24 अवताराणां 24 व्यूह इति तृतीयः विकल्पः आसीत्। तो एवं व्यूहान्तराणां द्विप्रकार व्यूहान्तराणाम् उल्लेखः यः आसीत्। अद्य भवता पठ्यते पुस्तकात् किं विचारणीयम्? एतद्व्यूहान्तरं नाम पञ्चरात्राभिशब्दितं आर्यस्य नयने देवा 12 इति व्यवस्थिताः। विभोरप्यनिरुद्धस्य हिताय जगतां हरेः प्रसरो विभो नाम पद्मनाभादे स्मृताः। अविश्य कुरुते यत्र देव नरादिकं जगद्धिदं जगन्नाथस्तत्केयं विभवान्तरम्। विभवान्तरं यत्र आविश्य यत् जगतः उपकाराय आवेशावतारः यद्भवति तस्य विभवान्तरम् इति संज्ञा भवति। देवर्षि पितृसिद्धाद्यैः स्वयं वा जगतां हिते निर्मितं भगवद्रूपमर्चा शुद्धचिन्मयी। त्रिगुणमयी महालक्ष्मी ये स्वरूप नाम इत्येष लेशतो मार्गः शुद्धस्ते संप्रदर्शितः त्रैगुण्यमपरं मार्गं गदन्त्यामे निशामय। पुरा विगते अध्याये द्विविधं रूपं प्रोक्तम् आसीत्, शुद्धं शुद्धेतरं च। एतावता यत् चतुर्व्यूह 12 और चतुर्व्यूह 24 व्यूह इत्यादि रूपं शुद्धम् आसीत्। शुद्धं रूपं कस्य? भगवत्या महालक्ष्म्याः। तदनन्तरम् इदानीम् अशुद्धं त्रिगुणात्मकं रूपं विवेचयति। यत्ते ज्ञानं पुरा प्रोक्तं तत्सत्त्वेन विवर्तते रजस्तया तदैश्वर्यं शक्तिश्चापि तमस्तया। प्राधान्येन रजस्तत्र सृष्टो संपरिवर्तते अभितः सत्त्वतमसि गुणौ द्वौ तस्य तिष्ठतः। या सा पूर्वं मया प्रोक्त कोटिकोटितमी कला तस्या कोटितमेनाहम् अंशेन विसृजे जगत्। पुरा एकः तत्र एकं पदम् आसीत्, तिलकालकं। तत् तिलकालकम् अतीव सूक्ष्मः भागः भवति। तिलकालके सूक्ष्मतरं भागः, तत् कोटितमः भागः।
कोटितमः भागः त्रिगुणात्मिका प्रकृतिर्भवति इति अभिप्रायः। प्राधान्येन रजसा यासा पूर्वं मया कोटितमी कला तस्य सुदे सर्वस्याद्या महालक्ष्मीः त्रिगुणाहं महेश्वरी रजो रूपमधिष्ठाय सृष्टिमिष्टां करोम्यहम्। अग्निशोममयो भावो दिव्यो स्त्रीपुंसलक्षणो बिभ्रति चारु सर्वांगी लोकानां हितकाम्यया चतुर्भुजा विशालाक्षी तप्त कांचन सन्निभा मातुलुंगं गदां खेटं सुधा पात्रं बिभ्रति अस्माभिः तद्दिनं परेद्यु तदानीं भवान् न आसीत् तदानीम् अस्माभिः पठितं जो पुनरावृत्तिः भवति शोभनं सप्तशत्यां भगवत्याः मूर्तिरहस्ये यादृशं महालक्ष्म्याः रूपं वर्तते सा एव अत्र अभिप्रेतं सा एव अस्य लक्ष्मीतन्त्रस्य अधिष्ठात्र्या भगवत्याः रूपं तप्तकाञ्चनवर्णाभा तप्तकाञ्चनभूषण चतुर्भुजा तप्तकाञ्चनसन्निभा मातुलुङ्गं गदां खेटं पानपात्रं च बिभ्रति महालक्ष्मी समाख्याता साहं सर्वांग सुंदरी सा एव महालक्ष्मी अस्याः लक्ष्मीतन्त्रस्य मुख्या प्रतिपाद्या देवता महाश्री सा महालक्ष्मी चंडा चंडी चंडिका अपि वर्तते चंडा तत्र क्रोधना कोपना चडिकोपे इति धातुः कोपना शुम्भनिशुम्भादि महिषादि निग्रहाय भगवत्या रौद्रं यत् रूपं भवति यस्मात् चण्डं च मुण्डं च गृहीत्वा तमुपागता चामुण्डै तथा लोके ख्याता देवीर्भविष्यति सा चामुण्डा एव चण्डिका भद्रकाली तथा भद्रकाली दुर्गा महेश्वरी त्रिगुणा भगवत्पत्नी तथा भगवती परा एता संज्ञास्तथा चान्यास्तत्र मे बहुधा स्मृताः विकारयोगादन्याश्च तास्ता वक्ष्याम्य चेततः लक्षयामि जगत्सर्वं पुण्यापुण्ये कृता कृते महनीयात् सर्वत्र महालक्ष्मी प्रकीर्तिता इत अवान्तरेषु बहुविधेषु रूपेषु सत्सु अपि महनीयत्वात् महालक्ष्मी एव सर्वत्र प्रधाना इति महत्वात् महनीयत्वात् महालक्ष्मी एव सर्वोत्तमं रूपम् इति प्रोक्तम् महद्भिः श्रयणीयत्वात् महाश्री इति गद्यते सा एव महालक्ष्मी एव महाश्री तत्र श्री श्रयणे इति धातोः महद्भिः श्रयणीयत्वात् महाश्री इति गद्यते चण्डस्य दयिता चण्डी चण्डत्वात् चण्डिकामता तत्र चण्डस्य दयिता इति चण्डः शिवाद्यपेक्षया चण्डः अत्र सप्तमेऽध्याये सप्तशत्यां ये चण्डमुण्ड इत्यादि चण्डमुण्डयोरत्र अभिप्रायः नास्ति चण्डस्य दयिता चण्डी चण्डस्य भगवतः रुद्रस्य चण्डी नो चेत् तत्र वैषम्यं भवति चण्ड नाम कश्चित् असुरः आसीत् सा च भगवत्या निगृहीता तस्य दयिता कथं स्यात् चण्डत्वात् चण्डिका मदा कल्याणरूपा भद्रास्मि काली च कलनात् सतां कलनात् काली कलयति भद्रं कलयति इति भद्रा भदि कल्याणे इति धातुः द्विषतां कालरूपत्वादपि काली प्रकीर्तिता द्विषतां कालरूपत्वात् कालः मृत्युः मृत्युपर्यायः तद्रूपत्वात् अपि काली इति प्रकीर्तिता सूर्यदां द्विषतां युगपत् सतसद्विधेः भद्रकाली समाख्याता मायाश्चर्यगुणात्मिका महत्वाच्च महामाया मोहनात् मोहिनीवता दुर्गा च दुर्गमत्वेन भक्तरक्षा विधेरपि तत्र भगवत्याः महालक्ष्मीरेव पर्यायाः सन्ति अभिधानानि सन्ति इति योजनात् चैव योगाहं योगमाया च कीर्तिता यतो हि जीवब्रह्मणोः ऐक्यविधायित्री अहमस्मि तेनैव अहं योगमाया च कीर्तिता माया योगे इति विख्याता ज्ञानयोजनतो नृणाम् ज्ञानेन ज्ञानं हि नाम अभेदज्ञानं तेन योजनात् माया योगा योगमाया माया योगा इति त्रिविधा योगसम्बन्धात् योगान्वयात् त्रिविधं रूपं भवति
योगाहमिति महालक्ष्म्या नाम्ना नाम वर्तते। सर्वत्र महालक्ष्मी एव मुख्यतः, यतो हि संवाद एव महालक्ष्मी शक्रयोरिन्द्रयोर् मध्ये संवादः भवति। स्वकीयं स्वरूपं भगवती महालक्ष्मी इन्द्राय ज्ञापयति। अतएव किमपि अग्रे सर्वेपि इमे भेदाः महालक्ष्मेरेव तावत् महालक्ष्म्या एव सन्ति। अत्र हिंदी टीकायां श्रीचरणः जी अत्र हिंदी टीकायां तत्र यास्क के अनुसार माया वयुनम ज्ञानम है, अर्थात ज्ञान ही माया है। संभवात्म्यात्म मायया, आत्म संकल्प से ही माया होती है। अत माया यास्क पठिते माया वयुनम ज्ञानम, यास्क वचनात् माया शब्दस्य ज्ञानार्थकत्वम् उक्तं भवति। टीकायां लिखितं संभवात्म आत्ममायया, आत्ममायया अत्र आत्ममाया आत्मसंकल्पेन यज्ञसंकल्पयोगादिति पत्युर्नो यज्ञसंयोगे इति अनुशासनसिद्धं रूपम्। भगवद्यज्ञस्य आश्रितजनक्षणरूपो ज्ञेयः, तत्रस्य संयोगात् पुरुषाकारत्वात् श्रीश्रयणे, अत्र श्री शब्दस्य व्युत्पत्तिः श्रीश्रयणे, द्वितीयः श्रीहिंसायाम् और तृतीयः श्रुश्रवणे श्रीप्रीणने शींग स्वप्ने इत्येभ्यः अस्य श्रीपदस्य व्युत्पत्तिः कृतम्। शोभनम्। अत्र माया द्विविधा वर्तते। योगमाया, एकः योगा, योजनात् एव योगाहम्, योजनात् अहं योगाः, द्वितीयः योगमाया, तृतीयः माया योगः। माया योगः तो माया योगः ज्ञानयोजनतो निर्णाम, ज्ञानयोजनं ज्ञानेन योजनात्। तत्कथं यतो हि माया यास्केन ज्ञानपर्यायत्वेन पठितम्। ऋग्वेदमपि तत्र वयुनं ज्ञान इति वर्तते। वयुनानि विद्वान्, वयुनानि तत्र वयुनानि विद्वान् इति वेदे उपनिषत्स्वपि बहु सकृतावृत्तं। युयोधस्मज्जुहोराण में वयुनानि विद्वान् यज्ञपर्यायः अपि भवति। भगवतोऽस्म्यहं विशालत्वात् स्मृता व्योम, अच्छा ये षाड्गुण्यपूर्णरूपत्वात् साहं भगवती स्मृता। अत्र षाड्गुण्यरूपम् उभयत्र सम्मति। षड्गुण्यं षण्णां भग इति ऐश्वर्यस्य समग्रस्य ज्ञानस्य यशस्या इति एतेषां षड्गुणानां यद्वा ज्ञान बल क्रिया वीर्य किमसीत् षड्गुणानां उभयता साहं भगवती स्मृता। भगवती भगवद यज्ञ संयोगात् पत्नी भगवतोऽस्म्यहम्। यज्ञस्य भगवतः संयोगात्, भगवतः यथा यज्ञवराहस्य संयोगात् पत्नी भगवतोऽस्म्यहम्, भगवतः पत्नी अस्मि, तेनापि भगवती इति पदं निष्पन्नम्। एकस्य स्वतः पूर्ण षड्गुण्यरूपत्वात्, द्वितीयः भगवतः यज्ञसंयोगात् पत्नी भगवतः पत्नी विशालत्वात् स्मृता व्योम, पूर्णाच्च पुरी स्मृता, परावरस्वरूपत्वात् स्मृता चाहं परावरः, सकनाच्छक्तिरुक्ताहं राज्ञहं रञ्जनात् सदा, सदा शान्तविकारत्वात् शान्ताहं परिकीर्तिता, मत्त प्रक्रियते विष्णुं प्रकटितः सास्मि कीर्तिता, श्रयन्ती श्रयणीयास्मि शृणामि दुरितं सताम्। राजनाथ यज्ञ अत्र विशालत्वात् स्मृता व्योम, व्यापकत्वात् विशालत्वात् व्योमरूपाहं, पूर्णात् पुरी स्मृता। पुरी धातुः, पुरी
विशालत्वात् व्योम व्योम मम नाम व्योम भवति पूर्णात् विश्वं व्याप्य यतो अहं स्थिता अस्मि अतएव अहं पुरी इति नाम्ना विख्याता स्मृता परावर रूप स्वरूपत्वात् स्मृता चाहं परावर परश्च अवरश्च परः प्रपञ्चावच्छिन्नः अवरः प्रपन्ननवच्छिन्नः तेन अहं परावर शकनात् शक्तिरुक्ताहम् ये शके धा शकनात् सामर्थ्यात् अहं शक्तिः अग्रे पठ्यतां शकनात् शक्तिरुक्ताहं राज्ञहं रञ्जनात् सदा अत्र राज्ञी इति पदं रञ्जनात् इति अनेन राज्ञी पदं निष्पादितं तच्च मध्ये नैरुक्तिकम् एव भवति राजनाथ ये राजिरी दीप्तौ इत्यनेन ये टीकायां पाठान्तरे राजनाथ इति सम्यक् प्रतीयते शकनात् शक्तिरुक्ताहं राज्ञहं रञ्जनात् सदा अत्र रञ्जनात् इति पदेन राज्ञी इति शब्दं न भवति पदं न भवति अस्य अर्थान्तरः राज्ञहं राजनात् सदा राजनात् राजिरी दीप्तौ इत्यनेन यतो हि भगवती भ्राजमानी राजिरी दीप्तौ दीप्त्यर्थं धातु येन अहं राज्ञी हिन्द्यां लिखितं हिन्द्यां वर्तते सकना सामर्थ्य के कारण मुझे शक्ति कहा जाता है, लोगों की रक्षा करके सुखी करती हूँ इसलिए राज्ञी कहा जाता है। मेरा स्वरूप निरंतर अविकारी रहता है, शांत रहता है, इसलिए मुझे शांता कहा जाता है। शांत विकारत्वात् यतो हि मम मयि विकाराः सर्वेपि षड्भाव विकाराः मयि प्रशमं यान्ति अतएव अहं शांता मत्तः प्रक्रियते विश्वं प्रकृतिस्तास्मि श्रयन्ति श्रेणीयास्मि शृणामि दुरितं सताम् शृणोमि करुणां वाचं शृणामि च गुणैर्जगते शयेन्त सर्वभूतानां रमेऽहं पुण्यकर्मणाम् इत्र ये श्री श्रयणे श्री हिंसायां श्री शुरु श्रवणे श्री प्रीणने शींग स्वप्ने रमुक्रीडायाम् एभ्यः भगवत्याः तत्तत् व्युत्पत्त्या अविधानानि प्रोक्तानि सन्ति। मत्तः विश्वं प्रक्रियते अतः प्रकृति श्रयन्ति श्रयणीय आश्रयणीयं यस्य आश्रय स्वीक्रियते अहं तादृशी श्रयन्ति शृणामि दुरितं सतां शृणामि श्री हिंसार्थं दुरितान् पाप्मा नाशयामि तेन सतां पाप्मा नाशयामि तेन अहं श्रीणामि शृणोमि करुणां वाचं करुणां दैन्यं भक्तादिभिः यत् स्तुवद्भिः यादृशी भगवती स्तूयते कारुण्यपूर्वकं तेषां वाचं शृणोमि तो श्रवणात् श्रीणामि च गुणैर्जगत् अत्र श्री प्रीणने सत्वरजतमात्मिका भूत्वा अहं जगतीं प्रीणामि तर्पयामि तत्तद्व्यापारे नियोजयामि इति वार्ता शयेयन्तः अत्र शींग स्वप्ने इति धातुना सर्वभूतानां ये कश्चित् अत्यधिकः यः वैयाकरण शब्दशास्त्रे अधिकः पण्डितः स्यात् स श्री इति पदस्य एभ्यः धातुभिः शींग धातु शींग इत्यनेन अपि श्री इत्यस्य श्री इति एनं निष्पादयितुं शक्नोति। ईडिता च सदा दैवै अच्छा श्रयन्तः सर्वभूतानां रमेऽहं पुण्यकर्मणाम् रमो इति रमेऽहं पुण्यकर्मणाम् ईडिता च सदा देवै शरीरं चास्मि वैष्णवम् एतान् मयि गुणान् दृष्ट्वा वेदवेदान्तपारगाः गुणयोगविधानज्ञा श्रियं मां सम्प्रचक्षते। यत् श्री मम श्री इति नाम भगवत्याः श्रियः येभ्यः कारणेभ्यः नैरुक्तिकी व्युत्पत्तिः शब्दशास्त्ररीत्या वा श्री इति पदस्य एतावता कति सन्ति श्रयणात् एक श्रयन्ति श्रयणीयात् श्रृणामि शृणोमि
और पुनश्रणामि और श्रीं स्वप्ने और रमुक् क्रीडायाम् एभ्यः अष्टविधा अर्थः अत्र प्रदत्तम्। अत्र श्रीचरणाः हिंदी व्याख्यायां श्री में श प्लस र प्लस ई है। शम से शयन्तः, र से रमा और ई से ईड अर्थात स्तुति का समावेश। तो इधर व्याख्यानों भी वर्तते। तत्र अत्यन्त ये तो नैरुक्तिकी व्युत्पत्तिः भवति। शयनात् शीङ् शयने इत्यस्मात् शकारम् आदाय, रमुक्रीडायाम् इत्यस्मात् रकारम् आदाय, ईडिता च सदा देवे इत्यस्मात् ई इति पदम् आदाय तत्र श्री इति रूपं भवति। किन्तु अस्मात् एकैकेन धातुना तत्र सर्वाणि रूपाणि साधितुं शक्यन्ते। तर्हि एव ये वेदवेदान्तपारगाः माम् एवं विधां जानन्ति। एतान् मयि गुणान् दृष्ट्वा वेदवेदान्तपारगाः गुणयोगविधानज्ञाः श्रियं मां सम्प्रचक्षते। साहमेवं विधा नित्या सर्वाकारा सनातनी गुणत्रयमधिष्ठात्री त्रिगुणा परिकीर्तिता गुणवैषम्य सर्गाय प्रवृत्ताहं सिसृक्षया तप्त कांचन वर्णाभा तप्त कांचन भूषणा। स्पष्टं गुणवैषम्य सर्गाय गुणेषु वैषम्यं क्षोभम् उत्पाद्य त्रिगुणात्मिका प्रकृति गुणेषु वैषम्यम् आदाय सत्वप्रधानेन सृष्टि रजप्राधानेन सृष्टि सत्वप्राधानेन पालयित्री और स्तमः प्राधानेन संहर्त्री इति गुणवैषम्य सर्गाय प्रवृत्ताहं सिशिक्षा इति पदेन अन्येषामपि कृत्यानां ग्रहणं भवति। तप्तकाञ्चन वर्णाभा तप्तकाञ्चन भूषणा निरालोकमिमं लोकं पूरयामि स्वतेजसा। निरालोकं कथम् इति अग्रे वक्ष्यति। शून्यं तदखिलं लोकं स्वेन पूरयितुं पुरा भरामि त्वपरं रूपं तमसा केवलेन तु सा भिन्नाञ्जन संकाशा दंष्ट्राञ्चित वरानना विशाल लोचना नारी बभूव तनुमध्यमा खड्गपात शिरखेटैरलंकृत कृताभुजा कबंधहारा शिरसि बिभ्राणा हि शिरस्रजम् सा मां प्रोवाच संभूता तामसी प्रमदोत्तमा नाम कर्म च मे मातर्देहि नमो नमः। तो ये अव्यक्त प्रक्रियायाम् अस्य ज्येष्ठा इति तत्र भवति श्री सूक्ते क्षुत्पिपासामलां ज्येष्ठां वेदारण्यकेऽपि क्षुत्पिपासी अन्वावर्तेते क्षुत्पिपासा। तो सा एव सर्वादौ सा आसीत्। यद् निरालोकमिमं लोकं पूरयामि तो निरालोकं लोकं पुरा अभावमुखेन यद् नासदीय सूक्तेऽपि वर्तते। पुरा यत् न सन्नासीत् भगवान् ऋग्वेदं तद्वत् सा भगवती पुरा ज्येष्ठा इति पदवाच्या उत्पन्ना। महालक्ष्मीमपेक्षया पुरा आसीत् सा ज्येष्ठा। सा भिन्नाञ्जन संकाशा दंष्ट्राञ्चितवरानना विशाललोचना नारी बभूव तनुमध्यमा खड्गपात्र शिरः खेट इत्यादि एकबन्धहार शिभ्राणा हि शिरस्रजं तत्सर्वं निदानशास्त्रे निदानम् एतत् अव्यक्त रूपिण्याः निदानं भवति। अव्यक्ते यत्किमपि भाविसृष्टिबीजं निगृहीतं भवति तत्सर्वम् अत्र निदानरूपेण भगवत्या अलङ्काररूप इत्यादीनाम् आभरणानां प्रतीकेन उदाह्रियन्ते ध्यायन्ते वा। सा मां प्रोवाच संभूता तामसी प्रमदोत्तमा नाम कर्म च मे मातर्। तो भगवती श्री किं कथयति? ताम् अब्रवं वरारोहां तामसीं प्रमदोत्तमां ददामि तव नामानि यानि कर्माणि तानि ते महाकाली महामाया महामारी क्षुधातृषा निद्रा कृष्णा चैकवीरा कालरात्रि दुरत्यया। ये यथावत् वर्तते प्राधानिक विकृतिके रहस्य यद् लिखितं तत् केचन श्लोकाः यथावत् तत्र उपन्यस्ताः सन्ति। महाकाली महामाया रहस्यत्रये वर्तते।
ये तानि तव नामानि प्रतिपाद्यानि नामभिः कर्माणि ते ज्ञात्वा योधीते सुश्रुते सुखम्। अपर्याप्तमिदं सर्गं मन्यमानाः मादिमं सत्त्वोन्मेषमयं रूपं भरामि स्मरेन्दु सन्निभम्। इदं ये आदिमं यत् आदिसृष्टिः औपसर्गिकी सृष्टिर्भवति, रौद्री सृष्टिः इति पुराणेषु अस्याः उल्लेखः वर्तते। तो तत् सर्गं रौद्रं सर्गम् अपर्याप्तं भवति, तत्र केवल संहारमुखेनैव सर्वं भवति। तो तम् अपर्याप्तं मन्यमाना अहम् आदिमं सर्गम् अपर्याप्तं मन्यमाना सत्त्वोन्मेषमयं रूपं स्मेन्दु सन्निभं। स्मेन्दु किं? रमेन्दु सन्निभं, चंद्रमा के समान सुंदर नारी को। अच्छा अच्छा, तत् सत्त्वप्रधानं रूपं स्वीकरोमि, रूपं भरामि। अक्षमालाङ्कुशधरा वीणापुस्तकधारिणी सा भववरा नारी नाम कर्म तदा यदाम् अदाम् आत्मनेपदम् अहम् इति भगवती आत्मनः वृत्तान्तं ज्ञापयति इंद्राय। महाविद्या महावाणी भारती वाक् सरस्वती आर्या ब्राह्मी महादेनुर्वेदगर्भा च धीश्चकी नामानुरूपं कर्मस्य सात्विक्या कार्यमद्भुतं वयं तिस्रो जगद्ध्यात्रो मातरश्च प्रकीर्तिताः। वयं तिस्रः वयं त्रिस्रः वयं नाम महाकाली महालक्ष्मी महासरस्वती त्रिविधाकार। तो मुख्या महालक्ष्मी एव या सा हंता हरेराद्या सर्वाकारा सनातनी शुद्धानंद चिदाकारा सर्वतः समतांगता साहं सशिक्षया युक्ता स्वल्पाल्पेन आत्मबिंदुना सृष्टिं कृतवती शुद्धां पूर्ण षाड्गुण्य विग्रहाम्। पुराया तामसी सृष्टि आसीत्, तामसं सर्गं तम अपर्याप्तं मन्यमाना अहं सात्विकं रूपं धृत्वा ईदृशीं सृष्टिं निर्मितवती। अनुज्झित स्वरूपाहं मदीये नाल्पबिंदुना महालक्ष्मी समाख्याता त्रैगुण्य परिवर्तिनी। रजः प्रधाना तत्राहं महाश्री परमेश्वरी मदीयं यत्तमो रूपं महामायेति सा स्मृता मदीयं सत्त्वरूपं यन् महाविद्येति सा स्मृता अहं च ते च कामिन्यो तावयं तिस्र ऊर्जिताः। अब इतः परं ये ऋग्वेदीय सूक्तं वर्तते, ऋग्वेदे अस्य वामीय सूक्ते स्त्रियः सती स्तात उमे पुंस आहो पश्यत् दक्षिणवान् न विचेतदन्धः। अस्य वामीये अस्मिन् मन्त्रे अग्रे अस्यैव मन्त्रस्य अग्रे व्याख्या वर्तते, सप्तशत्यामपि वर्तते। एवं युवतयः सद्यः पुरुषत्वं प्रपेदिरे चक्षुष्मन्तो नु पश्यन्ति नैतरे अतद्विदो जनाः। सृष्टवत्यस्तु मिथुनानि अनुरूपाणि च त्रिधा मदीयं मिथुनं यत्तनमानसं ऋषिरागृतं हिरण्यगर्भपदमाक्षं सुन्दरं कमलासनं प्रद्युम्नांशाद् इदं विद्युत् प्रभु सम्भूतं मयि मानसम्। एवं युवतया सद्यः पुरुषत्वं प्रपेदिरे इत्यस्य व्याख्यानं वर्तते। अग्रे पठ्यतां। धाता विधिर्विरिञ्चिश्च ब्रह्मा च पुरुषस्मृतः श्रीपद्मा कमला लक्ष्मीः तत्र नारी प्रकीर्तिता। संकर्षणां शतो द्वन्द्वं महामाया समुद्भवं त्रिनेत्रं चारु सर्वांगं मानसं तत्र यः पुमान् सरुद्र शंकरस्थाणुः कपर्दी च त्रिलोचनः तत्र त्रयीश्वरा भाषा विद्या चैव अक्षरा तथा कामधेनुश्च विज्ञेया शास्त्री गौश्च सरस्वती अनिरुद्धां सम्भूतं महाविद्या समुद्भवं मिथुनं मानसं यत्तत् पुरुषस्तत्र केशवः विष्णु कृष्णो ऋषिकेशो वासुदेवो जनार्दनः उमा गौरी सती चंडा तत्रस्ति सुभगा सती ब्रह्मणस्तु त्रयी पत्नी सा बभूव ममाज्ञया रुद्रस्य दयिता गौरी वासुदेवस्य चाम्बुजा रजसस्तमसश्चैव सत्त्वस्य च विवर्तनम्। स्पष्टम्। आदौ भगवत्या
मिथुनत्रितयम् उत्पादितं पश्चात् ब्रह्मणः हिरण्यगर्भस्य हिरण्यगर्भस्य प्रद्युम्नांशस्य हिरण्यगर्भस्य या ब्रह्माज पुरुषस्मृतः श्रीपदमा कमला लक्ष्मी अत्र किंचित वैषम्यं समायाति। संकर्षणात् पश्चात् अनिरुद्धांश संभूत महामाया मिथुनं मानसं यत्तत् पुरुषस्तत्र केशवः विष्णु कृष्णो ऋषिकेशो वासुदेवो जनार्दन उमा गौरी सती चंडा तत्र शेषभागा ये स्त्री अभूत ब्रह्मा पुरुषः तस्य पत्नी अभूत का विरिंची श्री पद्मा उमा गौरी श्री पद्मा कमला लक्ष्मी विष्णु हो और ये लोकरूढ़्या प्राधानिके रहस्येतु संकर्षणात् शिवस्य दयिता इमा कामधेनु साविद्या स्त्री गौश सरस्वती अनिरुद्धांश संभूतं महाविद्या समुद्भवं तदभूत हिरण्यगर्भस्य ब्रह्मणा पत्नी धातु विष्णु ही में रुद्रस्य विष्णोः उमा उमा नहीं उमा गौरी सती चंडी तत्र स्त्री सुभगा सती ब्रह्मणस्तु तयि पत्नी सा बभूव ममाज्ञया रुद्रस्य दयिता गौरी वासुदेवस्य चाम्बुजा वासुदेवस्य लक्ष्मी रजसस्तमसश्चैव सत्त्वस्य च विवर्तनम् ब्रह्मणस्तु त्रयीपत्नी सा बभूव ममाज्ञया ब्रह्मणः सरस्वती वाणी ब्रह्मण विष्णोः अम्बुजा लक्ष्मी आद्यं परमं तदेतत्ते कथितं मिथुनत्रयं मध्यमं कथितं शृणु। इदानीं केवलम् आदिमध्य अर्थात विष्णु ब्रह्मणः और विष्णोः इति प्रोक्तं मध्यमं परमं गुणानां तदिदं शृणु भाषया संसुम्भुव वाण्या सह विरिञ्चः अण्डमजीजनत्। तदनन्तरं व्युत्क्रमः वर्तते सर्वान्ते अनेन सृष्टिः विरिञ्चिः प्रतिपादितः विभेद एतत् स गौर्या सह शङ्करः ब्रह्मणा गौर्या वाण्या सह ब्रह्माण्डं निर्मीयते तं गौर्या सह रुद्रः भिनत्ति अण्डमध्ये प्रधानं तत् कार्यमासीत् तु वेदसः तदेतत् पालयामास पद्मया सह केशवः। स्पष्टम् एवमेव ऊहनीयम् अर्थक्रमे एवमेव ऊहनीयम् अत्र केवलं ब्रह्मणः सर्वान्ते प्रोक्तं ब्रह्मणः सृष्टि सर्वान्ते प्रोक्तम् तदेतन् मध्यमं पर्व गुणानां परिकीर्तितं तृतीयं पर्व वक्ष्यामि तदिहैकमनः शृणु। एकमनः शृणु। अंडमध्ये प्रधानं हि यत्तत् सदसदात्मकं त्रैगुण्यं प्रकृतिर्व्योम स्वभावो योनिरक्षरं तदेतत् सलिलीकृत्य तत्त्वमव्यक्तसंज्ञकं ऋषिकेशस्य भगवान् पद्मया सह विद्यया अप्सु संशयनं चक्रे निद्रा योगमुपागतः यासा प्रोक्ता महाकाली सा निद्रा तामसीख्यभूत। अत्र निद्रा योग इत्यत्र पदव्यत्ययः वर्तते योग निद्राम् उपागतः इति अस्य वर्ण पदव्यत्ययेन निद्रा योगः योग निद्राम् उपागतः तदेतत् सलिलीकृत्य तत्र ब्रह्माण्डमध्ये प्रधानं यत् सदसदात्मकं त्रिगुणात्मिका प्रकृतिः व्योम स्वभावो व्योमः अक्षरः यद् भवति अक्षरं तदेतत् सलिलीकृत्य सलिलं न कारणार्णवे एकभावं तत्र कारणभावं प्रापयित्वा तस्मिन् कारणार्णवे अव्यक्तनाम तत्त्वे अव्यक्त तत्त्वम् अव्यक्तसंज्ञकः भगवान् ऋषिकेशः
अव्यक्त नाम कारणार्णवः अव्यक्ते तत्र यत् क्षीरसागर इत्यादि लोकरूढ्या प्रसिद्धं तत्र अस्मिन् आगमे तत् अव्यक्तसंज्ञकं तत्त्वं भवति। ब्रह्माण्डे यत् सलिलं भवति ऋषिकेशस्य भगवान् पदमया सह विद्यया अप्सु संशयनं चक्रे निद्रायोगमुपागतः यासा प्रोक्ता महाकाली सा निद्रा तामसीख्यभूत शयानस्य तथा पद्मम् अभून्नाभ्यां पुरंदर तत्कालमयमाख्यातं पंकजं यत पंकजं जलाधिकरणं पद्मम् आधार पुष्करं तथा चक्रं च पुंडरीकं चेत्येवं नामानि तस्य तु। तत्र पद्मनाभस्य शयानस्य नाभिकमलात् नाभ्यां तत्कालमयमाख्यातं कालरूप पंकजम् उत्पन्नम्। अपंकजं पंके कलिलात् पंकात् न उत्पन्नम्, अतएव अपंकजम्। तत्कालमयमाख्यातं पंकजं यत पंकजं जलाधिकरणं पद्ममाधारं पुष्करं तथा चक्रं च पुंडरीकं च इत्येवं नामानि तस्य तु। तस्य नाम पद्मस्य। चक्रः पृच्छति चिदजित् तत्त्वमाख्यातं चेतनश्चित् प्रकीर्तितः अजित् त्रैगुण्यमित्युक्तं कीदृक् कालोपरस्मृतः। पुरा भगवत्या यत् प्रोक्तं सृष्टिः चिदचित् च यत् पुरा यत् शक्रेण पृष्टं तत् व्याख्यातं चेतनश्चित् प्रकीर्तितं। तो ये अचित त्रैगुण्यम् इत्युक्तं, तो ये इति प्रोक्तं भवता ये कालः किं भवति, कीदृक् कालो अपरः कालः किं भवति। हिरण्यगर्भ उक्तो यः पूर्वं लक्ष्मी समुद्भवः, लक्ष्मी समुद्भवः यः हिरण्यगर्भ। अत्र मन्ये कालः इति तत्कालमयमाख्यातं पंकजं कालमयम् इति भवति। कालोऽयं करणत्वेन वर्तते मन्मयः सदा तस्मात् अच्छा पठ्यताम्। प्रश्नं अधिगतं। कीदृक् कालोपरस्मृतः। अचिदंशो परकालस्त्रैगुण्यम् अपरं स्मृतं बलादिगन्तु यत्पूर्वं षाड्गुण्ये त्रिकमीरितम्। तदेतत् कालरूपेण सृष्टौ संपरिवर्तते स्वतश्चा परिणामेदं त्रैगुण्यं परिणामतत्। कालकाल्यात्मकं द्वन्द्वम् अचिदे तत् प्रकीर्तितं सृजन्त्या विविधान् भावान् मम देव्या महाश्रियः। कालोऽयं करणत्वेन वर्तते मन्मयः सदा तस्मात् कालमयात् पद्मात् विष्णुनाभिः समुद्भवात्। ब्रह्मा वेदमयो जज्ञे सत्रय्या सह वीर्यवान् हिरण्यगर्भयुक्तो यः पूर्वं लक्ष्मी समुद्भवः। महाकाली समुद्भूता यासा नारी त्रयी स्मृता तदेतन्मिथुनं जज्ञे विष्णोर्नाभि सरोरुहात्। पद्मं पद्मोद्भवद्वन्द्वं तदेतत् तृतीयं सह महान् तामसाख्यातो विकारः पूर्वकैर्बुधैः। प्राणो हिरण्यगर्भश्च बुद्धिश्चेति त्रिधाविधा पद्मपुंस्त्री समालम्बान् महत्त्वं तस्य शब्द्यते। गुणप्रणम्य तु गुणप्राणस्य तु स्पन्दो बुद्धेरध्यवसायता धर्माधिकम् अधर्माद्यं द्वयं पुंसां गुणोमतः। धर्मो ज्ञानं च वैराग्यम् ऐश्वर्यं चेति वर्णितः धर्मादिको गुणो यस्मात् अधर्माद्याः प्रकीर्तिताः। महान्तम् आविशन्त्येनं प्रेरयामि स्वसृष्टये प्रेर्यमाणात् ततस्तस्मात् अहंकारश्च जज्ञिवान्। पूर्वं शंकर प्रोक्तो महामाया समुद्भवः सा पत्नी या पत्नी तस्य गौरी सा जज्ञेभिमतिरत्र तु। आविश्यामुमहंकारं सृष्टये प्रेरयाम्यहं स बभूव त्रिधा पूर्वं गुणव्यतिकरात् तथा। अपमहंकारं त्रिविधम् अहंकारं सात्विकं राजसं तामसम् अहंकारम् आविश्य सृष्टये अहं प्रेरयामि। अहंकारात् पंचतन्मात्राणि। ये पुरा ये पंचीकरणम् अपि प्राचीनं पंचीकरणम् ईदृशमेव आसीत्। भगवदाचार्य प्रणीतं पंचीकरणम् ईदृशमेव आसीत्। तो महान्तम् आविशन्त्येनं प्रेरयामि स्वसृष्टये प्रेर्यमाण तस्माद् अहंकारश्च जज्ञवान्।
महन्तम् आवित्य ब्रह्मणो अव्यक्तम् अव्यक्तात् महत् महतो अहंकार। किंतु अत्र ब्रह्म नाम धर्म ज्ञानं च वैराग्यम ऐश्वर्यम इत्यादि ब्रह्म ब्रह्मणि नारायणाख्ये ब्रह्मणि स्वभावतः भवन्ति। धर्मादिकम् अधर्माख्यम अधर्माद्यम द्वयं पुंसो गुणो मतः। धर्मादिकम् अधर्माद्यम ये पुरा धर्मम अधर्मम ज्ञानम अज्ञानम वैराग्यम अवैराग्यम ऐश्वर्यम अनैश्वर्यम तत्सर्वम् उभयः उभयोः सर्वेषां ये विपरीतानां भगवती स्थितिर्वर्तते। ततः महन्तः अहं नाम अहं भगवती महालक्ष्मी महान्तम् आविशन्त्येनं प्रेरयामि स्वसृष्टये। प्रेरयामाण तत्तस्माद् अहंकारश्च जज्ञमान् महतो अहंकारः। ब्रह्मणो अव्यक्तम् अव्यक्तम् अव्यक्त पुरा अव्यक्त यत् प्रोक्तं सा निद्रा तृष्णा किम् इच्छैकवीरा कालरात्रि दुरत्या इत्यादिभिः यः पूर्वं व्याख्यातं तो तत् अपर्याप्तं मत्वा भगवती स्वयं अव्यक्त नाम्नी स्वयं अव्यक्त श्री इति भगवती महालक्ष्मी स्वयं सृष्टिं करोति। कथं करोति इति अस्य विस्तरः इदानीं क्रियते। महत्तत्वं महान्तम् आविश्य महत्तत्वम् आविश्य स्वसृष्टये सृष्ट्यर्थं जगतः सृष्ट्यर्थं प्रेरयामि। प्रेर्यमाणात् तत्तस्मात् अहंकारश्च जिज्ञमान् महतो अहंकारस्य उत्पत्तिः। पूर्वं यः शंकरः प्रोक्तो महामाया समुद्भवः ता या पत्नी तस्य गौरी सा जग्मे अभिमतिरत्र तु आविश्य अमम अहंकारं सृष्टये प्रेरयाम्यहम्। तो यदा शंकरः महामायया या शंकरः यः पुरा प्रोक्तम् और स गौर्याः तस्य पत्नी तं शंकरम् अहं सृष्टये प्रेरयामि। स बभूव त्रिधा पूर्वं गुण व्यतिकरात् तथा तामससत्त्वभूतादि तस्य सर्वमिदं शृणु। सर्वादौ यदानीं मया अर्थात् भगवत्या महालक्ष्म्या रुद्रः प्रेरितः सृष्ट्यर्थं गुणानां व्यतिकरात् तो ईदृशी सृष्टिरभूत्। भूतादेश तन्मात्रं तन्मात्रात् शब्दसंभवः मत्प्रेरिता शब्दमात्रात् स्पर्शमात्रं बभूवः स्पर्शस्तु शब्द स्पर्श उपनिषद अभी वर्तते न शब्द स्पर्श रूप रसगंधामे शुद्धंतां ज्योतिनं विरजा मत प्रेरिता शब्द मात्रा स्पर्श मात्रं बभूवः स्पर्शस्तु सर्प तन्मात्रा तन्मात्रात् प्रेरितान्मया तदासीद् रूप तन्मात्रं तस्माच्च प्रेरितान्मया रूपमाविर्बभूवाद्यं रसमात्रं ततः परं रसमात्रान्मया क्षिप्तात् तस्मात् जज्ञे रसस्ततः गंध तन्मात्रमप्यासीत् तस्माच्च प्रेरितान्मया शुद्धो गंध समुद्भूत इति यं भौतिकी विदा मात्राणि सूक्ष्मभूतानि स्थूलभूतानि चापरे शुद्धः गन्धः भवति शुद्धः गन्धः भवति जल अग्नि इति संयोग विरहितः जल अग्नि संयोग विरहितः विरहितः शुद्ध पुण्यो गंध पृथिव्यास्मि गीतायां वर्तते। गंधे पुण्यत्वं किं यथा हि गन्धः जल संयोगेन वन्य संयोगेन पूतिः तस्मिन् विकृतिः समायाति। यदानीं जल और अग्नेः वह्नेः संयोगः न भवति शब्द अर्थात् गन्धरसयोः रस और रूपयोः यदानीं संयोगः न भवति तस्य शुद्धः गन्धः शुद्धो गन्धः समुद्भूत इति यं भौतिकीविदा मात्राणि सूक्ष्मभूतानि स्थूलभूतानि चापरे शब्दादयः समाख्याता गुणा शब्दादयस्तु ये स्थूलभूत विसर्गास्ते नान्ये शब्दादयो गुणाः शान्तत्वं चैव घोरत्वं मूढत्वं चेति तत्त्रिधा सत्त्वाद्युन्मेष रूपाणि तानि सूक्ष्मेषु सन्ति न तेन तन्मात्रता तेषां सूक्ष्माणां परिकीर्तिता सुखदुःखादि दायित्वा स्थूलत्व मितरत्र तु स्थूलानामेव भूतानां त्रिधा अवस्था प्रकीर्तिता सूक्ष्माश्च पिदजाश्चैव प्रभूता इति भेदतः घटाद्या विविधा बाह्या प्रभूता शब्दते शुक्ल शोणित संभूता विशेषा पिदजा स्मृता सूक्ष्मास्तु पंचभूतास्यु सूक्ष्मदेह व्यपाश्रयाः सर्गो भूतादितो पितृजा इत्यस्य
हिन्द्यां व्याख्या पठ्यतां पितृजा इत्यस्य। पितृजाः, इन्हें पितर कहा जाता है। घट आदि दृष्टिगोचर वस्तुएं इनके स्थूलत्व के बोधक हैं। शुक्ल शोणित उत्पत्ति होने के कारण ये पितृपद प्राप्त है, इन्हें पितर कहा जाता है। सूक्ष्मास्तु पंचभूतास्यु सूक्ष्मदेह व्यपाश्रयाः सर्गो भूतादिजो केवं कर्मशः परिकीर्तितः। अहंकारस्य यावंशो रजस्तत्सत्त्वसमाश्रयो वैकारिक इति प्रोक्तः सात्विकोंशस्तयोपरः तैजसः कथितसद्भिस्तयो सृष्टिमिमां शृणु वैकारिकादहंकारात् आसीच्छोत्रादितीन्द्रियं कर्मेन्द्रियं च वागादि अहंकारं यद् भवति सात्विकं राजसं वैकृतिकं सात्विकं सात्विकं और वैकारिकं तामसं। तो येभ्यः त्रिविध अहंकारेभ्यः कर्मेन्द्रिय और ज्ञानेन्द्रियाणि और एतेषां मनबुद्धि अहंकार इत्यादीनां उत्पत्तिः कथं भवति इति अग्रे वक्ष्यते। कर्मेन्द्रियां च वागादि तेजसांश प्रवर्तते। पठ्यताम्। श्रोत्रत्वक् श्रोत्रं त्वक् चैव चक्षुश्च जिह्वा घ्राणं च पंचमं बुद्धीन्द्रियाणि पञ्चाहुः शक्तिरेषा मदात्मिका वाक् च हस्तौ च पादौ च ततोपस्थं च पादौ च कर्मेन्द्रियाणि पञ्चाहुः शक्तिरेषा मदात्मिका यासा विज्ञान शक्तिर्मे पारंपर्य क्रमागता बुद्धीन्द्रियाण्यधिष्ठाय विषयेषु प्रवर्तते क्रियाशक्तिश्च यासा मे पारंपर्य क्रमागता कर्मेन्द्रियाण्यधिष्ठाय कर्तव्येषु प्रवर्तते। श्रोत्रस्य विषय शब्द श्रवणं च क्रियामता पदश्च विषय स्पर्श स्पर्शनं च क्रियामता चक्षुषो विषयो रूपं दर्शनं च क्रियामता जिह्वाया विषयो रसो रसनं च क्रियामता प्राणस्य विषयो गन्धः आघ्राणं च क्रियामता मृत्ययो विषयेश्वस्य श्रोत्रादे श्रवणादयः आलोचनानि कथ्यन्ते धर्मी मात्र ग्रहश्च सः दिक्च विद्युत् तथा सूर्य सोमो वसुमती तथा अधिदैवमिति प्रोक्तं क्रमाच्छोत्रादि पंचके अधिभूतमिति प्रोक्त शब्दाद्यो विषयक्रमात् श्रोत्रादि पंचकं त्वेतत् अध्यात्मं परिकीर्तितं श्रोत्रादेः सात्विका सृष्टिः वियदा दिव्योपेक्षया। अधिदैवत अधिभौतिक अध्यात्मम् एतेषाम् अधिदैवतं श्रोत्रादि पंचके आलोचन दिक् श्रोत्रस्य दिक् अधिदेवता त्वक् इत्यस्य वायुः सूर्यः अस्य नेत्राणां सोमः वसुमती पृथ्वी भवति। अत्र औपनिषत् क्रमात् किञ्चित् भेदः वर्तते। तत् सूक्ष्मेक्षिकया ज्ञात्वा येषामेव मतम् येषां क्रमे येषां मतम् एव तावत् स्वीकार्यम्। अधिभूतम् इति प्रोक्तः शब्दाद्यो विषयक्रमात् श्रोत्रादिपञ्चकं तु एतत् अध्यात्मं परिकीर्तितं। श्रोत्रादिपञ्चकम् अध्यात्मं येषां विषयानि अधिभूतम् और येषाम् अधिष्ठाता देवादयः ते भवन्ति किम् अधिदैवम् श्रोत्रादि सात्विकात् सृष्टिर्वियदादि विवेक्षया। श्रोत्रादि पंचकम् अध्यात्मम् तेन भौतिकमित्युक्तं क्रमाश्रोत्रादि पंचकं वाचस्तु विषय शब्द इदानीं वाक् इत्यादीनां वचनादान गमन विसर्ग आनंद इति पंच कर्मेन्द्रियाणां विषयाः। हस्तस्य इदानीम् एतेषाम् अधिदेवता अग्निः वाक् इत्यस्य अधिदेवता अग्निः और इंद्रः हस्तयोर अधिदेवता विष्णुः पादयोः अग्निर्मे वाचि श्रुतः इंद्रो मे बले श्रुतः बलगुं हृदये वायुर्मे प्राणे श्रुतः प्राणो हृदये हृदयं मयि अमृतेति तत्र अस्यापि तत्सर्वं वैदिकं भवतां संहितायां यत् प्रोक्तं तत् यहापि आगमेपि एवमेव स्वीक्रियते।
मित्रस्य शमाज्ञया अधिदेवा विचक्षणैः शब्दपञ्चात्मकं चैव वागादेर्विषयो हि सः एकैकस्य इन्द्रियाणाम् अधिदैवतम् विषयाः तो वाक्पाणिपादोपस्थपायोः इन्द्रियाणि सन्ति एतेषाम् अग्निः इन्द्रः विष्णुः यमः प्रजापतिः अधिदैवता वचनादानगमन विसर्ग आनन्दाः अध्यात्म तद्वत् सर्वं ज्ञानेन्द्रिय कर्मेन्द्रियाणि मन बुद्धि चित्त अहंकार एतेषामपि एवमेव ऊहनीयम् सोऽधिभूत इति प्रोक्तो वागादिध्यात्मम् उच्यते मनस्तु सहकारी अस्मिन् उभयत्रापि पञ्चके अत्र मनः पृथक् न गण्यते मनः येषां सहकारी एव मन्यते उभयत्रापि ज्ञानेन्द्रियगणैश्चैतत् विकल्पं तनुते मनः विकल्पो विविधा क्लृप्ति तच्च प्रोक्तं विशेषणं धर्मेण सह सम्बन्धो धर्मनिश्च स उच्यते विकल्प पंचधा ज्ञेयो द्रव्य कर्म गुणादिभिः दण्डीति द्रव्य संयोगात् शुक्लो गुण समन्वयात् गच्छतीति क्रियायोगात् पुमान् सामान्य संस्थितेः लित्थः शब्द समायोगात् इतीयं पंचधा स्थितिः कर्मेन्द्रिय गणैश्चैतः संकल्पं तनुते मनः औदासीन्य च्युतिर्यासा संकल्पोद्योगनामिका अहंकारेण चैतस्मिन् उभयत्र गणे स्थितिः ज्ञानेन्द्रिय गणेशोऽयम् अभिमानेन वर्तते देशकालान्वयो ज्ञातुः अभिमान प्रकीर्तितः ममाद्य पुरतो भाति एवं वस्तु प्रतीयते कर्मेन्द्रिय गणे द्वेष संरम्भेण प्रवर्तते संकल्प पूर्व रूपस्तु संरम्भ परिकीर्तितः बुद्धिरध्यवसायेन ज्ञानेन्द्रिय गणे स्थिता बुद्धिरध्यवसार्थ अवधारणमुदीयते अवधारणमर्थानां निश्चयः परिकीर्तितः कर्मेन्द्रिय गणे बुद्धिः प्रयत्नेन प्रवर्तते त्रयोदश विधं ज्ञेयं तदेतत् करणं बुधैः बाह्यं दशविधं ज्ञेयं त्रिधान्तः करणं स्मृतं त्रयोविंशतिरेते तु विकाराः परिकीर्तिता अत्र अंतःकरण त्रिधा एव आगमे वर्तते मन बुद्धि अहंकारः बुद्धिरध्यवसायात्मकत्वं मनः संकल्पात्मकत्वं अहंकारस्य अहंकृतिः विकारा परिकीर्तिता करणानि दशत्रीणि डित्थः शब्द समायोगात् इतीयं पंचधा स्थितिः डित्थः भवति क्रीडनकं क्रीडा हस्ती इत्यादिकं खिलौना इति देशभाषायां टॉय करणानि दशत्रीणि सूक्ष्मांसा स्थूल संभवाः एतत् सूक्ष्म शरीरं तु विराज परिकीर्तितं व्यष्टयः सूक्ष्मदेहाश्च प्रतिजीवं व्यवस्थिताः अपवर्गे निवर्तन्ते जीवेभ्यस्ते स्वयोनिजाः अन्योन्यानुग्रहेणैते त्रयोविंशतिरुत्थिताः महदाद्या विशेषान्ता ह्यण्डमुत्पादयन्ति ते तदण्डमवद्धैमं सहस्रांशसमप्रभं तस्मिन् प्रजापतिर्जज्ञे विराट् देवश्चतुर्मुखः विराजश्च मनुर्जज्ञे मनोस्ते मानवाः स्मृताः मरीचि प्रमुखास्तेभ्यो जगदेतच्चराचरं प्रकारोऽयम् अमोद्यत्या रेशतस्ते प्रदर्शितः स्वतः शुद्धा विचिच्छक्तिः संविद्धात् नाद्य विद्यया दुःखं जन्म जराद्युत्थं तत्र स्था प्रतिपद्यते शुद्ध विज्ञान संबद्धात् शुद्ध कर्म समन्वयात् यदा धुनोत्य विद्यांतां तदा सानन्दमश्नुते या प्रकारो अयं प्रकारः लेशतः प्रदर्शितः संक्षेपेण प्रदर्शितः चित् शक्तिः पुरा भगवत्या प्रोक्तम् अहं संविद् रूपा अहं स्वतः शुद्धापि चित् शक्तिः संविद्धा अनादि अविद्यया इदानीं भिद्यते संविद्धा विद्धा भवति तदानीं दुःख जन्म जरा इत्यादिकं प्रतिपद्यते प्राप्नोति इदानीं ज्ञानसम्बन्धात् शुद्धकर्म समन्वयात् सा एव शुद्धा चित्शक्तिः अविद्यां धुनोति तदा सा आनन्दम् अश्नुते परमानन्दं
अश्नुते और पाठभेदे आनन्त्यम् अश्नुते। आनन्त्य इति पक्षे पक्षः श्रेष्ठतरः प्रतीयते, यतोहि यावत् अविद्यया विद्धा यावत् भवति शुद्धा चित्शक्तिः तावत् सा संकोचमापन्ना। यदानीं सा अविद्यां धुनोति तदानीं सा धुनोति नाम अविद्यां पराभावयति, तदानीं सा आनन्त्यम् अश्नुते, स्वमहिमिनि एव स्वसंविदाकारतया तस्याः अवस्थानं भवति। प्राकृतशक्तिप्रकाशो नाम पंचमोऽध्यायः। ओम नारायणः परो व्यक्ता दण्डं त्यक्तसम्भवं मण्डलस्यान्तस्तु मे लोकाः सप्तद्वीपा च मे दिवि। प्रणमामि श्री चरण। नारायण। नमो नारायण।